श्री हनुमत रक्षा स्तोत्रम। वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटंकं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटंकं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटंकं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटंकं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैरिभिदं वहन्तं शैलं परे संकलहारटंकं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत्
स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैर्भिदं वहन्तं शैलं परे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैर्भिदं वहन्तं शैलं परे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैर्भिदं वहन्तं शैलं परे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैर्भिदं वहन्तं शैलं परे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशाशकरमर्दनम् उज्जदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वयं शोभि मुखाम्भोजं हरिं भजे वामं करे वैर्भिदं वहन्तं शैलं परे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उज्जदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ
दशास्यकरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वय संशोभि मुखाम्भोजं हरिं भजे आमं करे वैर्भिदं वहन्तं शैलं परे सङ्कलहारटङ्कं दधानमच्छा च सुवर्णवर्णं भजे ज्वलत्कुण्डलमाञ्जनेयं पद्मरागमणिकुण्डलतविषा पाटलीकृतकपोलमस्तकं दिव्यहेमकदलीवनान्तरे भावयामि पवनानन्दनम् उद्यदादित्यशङ्काश मुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भयां कलये मारुतात्मजं वामहस्ते महाकृच्छ दशास्यकरमर्दनम् उद्यदीषणकोदण्डं हनुमन्तं विचिन्तयेत् स्फटिकाभं स्वर्णकान्तिं द्विभुजं च कृताञ्जलिं कुण्डलद्वय संशोभि मुखाम्भोजं हरिं भजे इति श्री हनुमद्रक्षास्तोत्रं सम्पूर्णम्।